ओम श्रीगुरुभ्यो नमः। हरिः ओम्। प्राक्कक्षायां मीमांसकमतानुरोधेन आप्तत्वस्य निर्वचनं किं भवति इत्यादि अनुरोधेन संसाधितः यः हेतुः तस्य हेतोः तादृशहेतुना इष्टसाधनत्व अनुमितिः कथं भवति इति विचारं कृत्वा अनन्तरं वस्तुतन्त्रे इष्टसाधनत्वमस्ति न वा इत्याद्यपि विचारितं। ततो गत्वा यद्यपि व्यापारत्वम् अतिप्रसक्तमस्ति तथापि शक्यतावच्छेदकम् अतिप्रसक्तं तथापि तादृश अर्थविशेषलाभः संसर्गविशेषलाभः सम्पादयितुं शक्यते इत्यंशः तत्र दृष्टः आसीत्। इदानीं तत्रैव व्याख्यानम्। ततश्च लिङ्गर्थव्यापारस्य निरुक्तरूपत्वात् अतश्च लिङ्गादेर्निर्दोषत्वेन अनाप्तभिन्नत्वे अवधारिते इत्येवं तत्र उक्तम्। अतः अतश्च नाम किम् इति चेत् लिङ्गर्थव्यापारस्य निरुक्तरूपत्वात्। निरुक्तरूपत्वं नाम तादृश अयमत्र प्रवर्ततामित्याकारक इच्छा निष्ठ विषयित आश्रयत्वं वर्तते किल तद् तादृशविषयिताश्रय अपूर्वधर्मबोधकत्वादित्येवम् अपूर्वधर्मरूपत्वादित्येवं तत्र पूर्वम् एवं निरूपितं तादृश अपूर्वे धर्मे अपूर्वं नाम अलौकिके धर्मे एवञ्च अयमत्र प्रवर्ततामिति लौकिके इच्छायां तुल्याविषयिता अस्माभिः स्वीक्रियते इत्युक्तम्। अतः तादृशतुल्यविषयितवत्त्वे सति इत्येवम् अभिप्रायः अस्ति। वेदे पुरुषस्य आप्तस्य अभावादाः लिङ्गादेः निर्दोषत्वेन अनाप्तभिन्नत्वे अवधारिते इति। आप्तः पुरुषः स्वतन्त्रतया वाक्यस्य निर्माता वेदस्य इति नाङ्गीक्रियते इति उक्त्वा तथा उक्तम्। लिङ्गादेः निर्दोषत्वेन अनाप्तभिन्नत्वे अवधारिते इति। अन्यथा पुरुषमादाय अपि वक्तुं शक्यते ईश्वरः एव आप्तः तादृश ईश्वररूप आप्त अनिष्ट इच्छा इत्यादि वक्तुं शक्यते स्म, परन्तु अत्र तथा न स्वीक्रियते इति। यतोहि पुरुषः नास्ति इति कृत्वा तथा अनाप्तभिन्नत्वे अवधारिते इत्यादि वक्तव्यम् आपन्नम्। पौरुषेये शब्दे वक्तृबुद्धिगतभ्रमप्रमादादिदोषाः सम्भवन्ति, वैदिके तु ते न सम्भवन्ति, अतः लिङ्गादेर्निर्दोषत्वम्। पौरुषेये शब्दे वक्तृबुद्धिगतभ्रमप्रमादादिदोषाः सम्भवन्ति। शब्दे शब्दोच्चारणकर्तरि यः दोषः अस्ति सः शब्देपि भवति इत्येवम्। इदानीं कश्चिद् वदति तत्र वस्तुतः पुरतः रज्जुः अस्ति, पुरुषस्य भ्रमः जातः, तत्र सर्पः अस्ति इति आगत्य सः अन्यस्य निकटे वदति तत्र मया सर्पो दृष्टः इति वदति इति वाक्यं प्रयुङ्क्ते पुरुषः। तत्र तावत् वस्तुतः सर्पः नासीत्। तर्हि वक्तृबुद्धिगतभ्रमः भ्रमत्वम् इत्येवं बुद्धिगतभ्रमत्वं नाम वक्तुः भ्रमः अस्ति इति कृत्वा तथा भ्रमानुरोधेन शब्दप्रयोगं कृतवान्, तर्हि अत्र शब्देपि दोषः अस्ति इति वक्तुं शक्यते। व्याकरणरीत्या सर्वं सम्यक् अस्ति। तत्र सर्पः मया दृष्टः, तत्र सर्पः अस्ति इति वा किञ्चित् वदति चेत् तथा व्याकरणानुरोधेन दोषः न स्यात्, परन्तु अयं विषयसाधकः न भवति अयं शब्दः। एवं किमर्थं भ्रमपूर्वकतया शब्दोच्चारणं जातमस्ति इति कृत्वा तद्वत्। अतः भ्रमप्रमादादिदोषाः वक्तृगताः शब्देपि सम्भाव्यन्ते, शब्दे सम्भाव्यन्ते इति कृत्वा दोष नाम पौरुषेयवाक्ये निश्चयः न भवति। वैदिके तु ते न सम्भवन्ति। अत्र केनचित् पुरुषेण उच्चारितमिदं वाक्यमिति नैव अस्ति किल। अतः लिङ्गादेः निर्दोषत्वम् इत्येवम्। अतश्च आप्तत्वनिश्चयः न प्रवृत्तिप्रयोजकः, किन्तु अनाप्तभेदनिश्चयः इति भावः। अत्र निर्दोषत्वेन अनाप्तभिन्नत्वे अवधारिते इत्युक्तम्। अस्य आप्तत्वनिश्चयः प्रवृत्तिं प्रति प्रयोजको न, अनाप्तभेदनिश्चयः
आप्तत्व निश्चयं विना अयम् अनाप्तः इत्येवं निश्चयः अस्ति चेत् तत्र कदाचित् एतन्न भवति। अतः अनाप्तभेदनिश्चयः अपेक्षते इत्येवम्। स्वतः आप्तत्वनिश्चयः अस्ति चेदपि वक्तुं शक्यते, तथा दोषः अत्र उद्भावयितुं न शक्यते। प्रकृते लिङ्गः सङ्ग्रहः भवतु इत्येतदर्थं तथा निरूप्यते, अन्यत् किमपि नास्ति। समानसंविदिति यागविषयकत्वे यागविषयकत्वे कृतेर्बुद्धे सति कृतिविषयत्वं यागे बुध्यते इत्यर्थः। लिङ्गादेर्निर्दोषत्वेन अनाप्तभिन्नत्वे अवधारिते समानसंवित् संवेद्यतया एव अत्र एतैः एवं व्याख्यातम्। यागविषयकत्वे कृतेर्बुद्धे कृतिः यागविषयिणी इति ज्ञातं चेत् कृतिविषयत्वं यागे अवगम्यते इति समानसंवित् संवेद्यते। तत्र वस्तुतः एवं भाति, तदभिप्रायेण नास्ति, यतोहि अत्र कृतेः विषयः अत्र न इदानीं प्रसक्तः। कृतिविषयत्वम् अत्र पूर्वं बहु पूर्वमासीत्। यागविषये कृतिसम्बन्धाच्च इत्यादौ तदासीत्। तस्य इदानीम् अत्र परामर्शः इत्यादि न युज्यते। अपि तु एवं लिङ्गादेर्निर्दोषत्वेन अनाप्तभिन्नत्वे अवधार्यते। नाम लिङ्गादिशब्दः अनाप्तभिन्नः इत्येवम् अवधारितं चेत् लिङ्निष्ठः अनाप्तभिन्नवृत्ति तादृश अनाप्तभिन्नवृत्तिव्यापारः इति वक्तुं शक्यते। अतः तत्र समानसंवित् संवेद्यत अनीत। अन्यत्रापि बहु पूर्वमपि तत्र लौकिकस्थले समानसंवित् संवेद्यत इत्यादि उच्यते। तस्मिन्नपि काले पुरुष तादृश आप्तत्व पुरुषस्य आप्तत्वे अवधारिते पुनः समानसंवित् संवेद्यत आप्तसमवेत इच्छा इति अवधारणं कर्तुं शक्यते इति पक्षः आसीत्। अस्तु, तत्र पूर्वम् आसीत्। तदाश्रयस्य प्रमाणान्तरेण आप्तत्वावगमे समानसंवित् संवेद्यतया इति पूर्वमपि समानसंवित् संवेद्यते इत्यासीत्। अतः तदाश्रयस्य तादृश इच्छाश्रयस्य प्रयोजकवृद्धस्य प्रमाणान्तरेण वचनेङ्गितादिना वा आप्तत्वं यदि अवधारितं चेत् समानसंवित् संवेद्यतरैव किम् अवगम्यते, आप्तनिष्ठ इच्छा इत्यवगम्यते इत्येवमासीत्। तत्रापि समानसंवित् संवेद्यतया इति कथं व्याख्यातं? पाकविषये कृतिविषये इच्छायाः आप्तनिष्ठत्वे अवगते तद्बलात् प्रकृतार्थसिद्धिरित्याश्रयः। आप्तनिष्ठत्वं समानसंवित् संवेद्यतया अवधारयितुं शक्यते इति पूर्वमासीत्। तद्वत् अत्रापि वक्तव्यं भवति। अस्ति समानसंवित् संवेद्यते यागविषयकत्वे कृतेर्बुद्धे इत्याद्यपेक्षया तत्र लिङ्गः निर्दोषत्वेन अनाप्तभिन्नत्वम् अवधारितं। नाम तादृश परिष्कृत आप्तत्वम् अवधारितं चेत् तुल्यवित्तिवेद्यतया अयं व्यापारः विजातीयव्यापारः लिङ्निष्ठः इत्येवं वक्तुं शक्यते तुल्यवित्तिवेद्यतया इति युज्यते। कृति यागविषयोः यः अंशः उक्तः स तु अस्ति। अत्रापि समानसंवित् संवेद्यते अस्ति न इति न वदामः, परन्तु प्रकृते तु प्रसक्तः विचारः लिङ्गः आप्तत्वावधारणम् अनाप्तभिन्नत्वावधारणम्। तद्रीत्यैव नेतुं वरम् इति भाति। अस्तु, प्रतरणादीति आदिना भ्रमादेर्ग्रहणं कदा कश्चित् पुरुषस्य प्रतरणाद्यजन्य इत्यस्ति, तत्र आदिशब्देन भ्रमः स्वीकर्तुं शक्यते। भ्रमानुरोधेन हिताहितोपदेशकर्तृत्वं तद्भिन्नोपदेशकर्तृत्वम् इत्यादिकमपि कदाचित् भवति। पुरुषस्य भ्रमः अस्ति, तत्र पुनः समन्वयः मास्तु इत्येतदर्थम् आप्तत्वसमन्वयः मास्तु इत्येतदर्थं भ्रमः अपि तत्र ग्राह्यः।
तथा च प्रतरण अजन्यः यः हिताहितोपदेशः तज्जनकः यः लिङ्गादिशब्दः तन्निष्ठो तन्निष्ठः यागेयं प्रवर्ततामित्याकारकः यः व्यापारः तद्विषयीभूता जागृतिः तद्विषयत्वं यागे एतद्रूपं हेतुज्ञानम् इत्यर्थः स्पष्टं तत्र विग्रहादिकं प्रदर्श्य उक्तं अजन्यः यः हिताहितोपदेशः प्रतारणाद्यजन्यहिताहितोपदेशः इत्यस्ति अतः प्रतारणाद्यजन्यत्वं हिते इति कदाचित् भायात् अतः अजन्यत्वम् उपदेशविशेषणं तादृश उपदेशस्य जनकः यः लिङ्गादिशब्दः तादृश उपदेशकर्तृत्वे सत्यस्ति कर्तृत्वं च जनकत्वरूपम् उपदेशः उपदेशस्य जनकः यः लिङ्गादिशब्दः तन्निष्ठः व्यापारः यागेयं प्रवर्ततामित्याकारकः व्यापारः तादृशव्यापारविषयीभूता कृतिः तद्विषयत्वं यागेति एतादृशहेतुज्ञानमित्यर्थः तथैव जायते मानसं जायते तथैव नाम यथा लोके उपपादितं तद्वदेव अत्रापि भवति इति अत एव लोकवेदसाधारणमित्यस्ति अत एव इत्यस्य इदमुच्यते एतादृशहेतुज्ञानस्य आवश्यकत्वादेव अत्रापि वैदिकस्थलेपि एतादृशं हेतुज्ञानम् आवश्यकम् इष्टसाधनत्वाद्यनुमानार्थम् अतः अस्माभिः उभयसाधारणम् आप्तत्वम् उच्यते इत्येवम् पूर्वं प्रतारणाद्यजन्यहिताहितोपदेशजनकनिष्ठ इत्यस्य समासः उक्तः मया अत्र आप्तत्वनिर्वचने इति उक्तं पूर्वम् अस्य हेतोः हेतुघटकीभूतप्रकरणाद्यजन्य इत्यादि निरूपणं कृतं पूर्वम् अत एव नाम तत्र एतादृशहेतुज्ञानं वैदिकस्थलेप्यपेक्षते इति कृत्वा तद्भिन्नोपदेश इदानीं तादृश आप्तत्वनिर्वचनं यदस्ति तादृश आप्तत्वनिर्वचने यद्वितीयं तदुच्यते हिताहितभिन्नोपदेश अकर्तृत्वम् इत्यर्थः तद्भिन्नोपदेशः इति न तच्छब्देन हिताहित परामर्श हिताहित उपदेशपरामर्श पूर्वं हिताहितोपदेशकर्तृत्वमित्युक्तम् इदानीं हिताहित भिन्न उपदेश अकर्तृत्वम् इत्यर्थः प्रस्तुतार्थमाह अतश्चेति निरुक्तरीत्या हेतुज्ञानस्य लाभादित्यर्थः अतश्च तेनेष्टसाधनत्वात् दिनमितिः इत्यत्र निरुक्तरीत्या पूर्वोक्तया रीत्या हेतुज्ञानं सम्भवति इति कृत्वा इत्यर्थः तेन यागेयं प्रवर्ततामित्याकारकाप्तनिष्ठ अलौकिकधर्मरूपव्यापारविषय कृतिविषयत्वरूपहेतुना अतश्च तेन इष्टसाधनत्वानुमितिः तेन नाम हेतुना पूर्वोक्तेन हेतुना इत्यर्थः सर्वानुभवसिद्धत्वादः भ्रमप्रमासाधारण्येनेति इदं तु अनुभवारूढं भ्रमः अस्ति चेदपि भ्रमात्मकपरामर्शेण अनुमितिर्जायते अनन्तरं प्रमात्मकपरामर्शेणाप्यनुमितिर्जायते अनुमितिं प्रति भ्रमप्रमासाधारण्येन हेतुज्ञानं कारणं तद्वदत्रापि भवतु इति शङ्का अनुभवानुरोधेन एवञ्च इष्टसाधनत्वसिद्धिर्मास्तु इत्येतदर्थं शङ्का अस्ति भवन्मते इष्टसाधनत्वादेः अनुमेयत्ववादिनः भवतः मते अनुमितिरेव न भवन्मते यागादौ इत्यस्ति तत्र इष्टसाधनत्वं वस्तुतन्त्रे अस्तीति भवता स्वीक्रियते तन्न स्यात् इत्येवम् इष्टसाधनत्वादेः अनुमेयत्ववादिनो भवतां मते अतः भवद्भिः इष्टसाधनत्वम् अनुमीयते तद् भ्रमात्मकमपि स्यात् तथा सति विषयसिद्धिर्न भवति अतः श्रमः इत्येवम् अतः तत्र लिङ्गवाच्यत्वमेव स्वीक्रियतां लिङ्गवाच्यत्वमस्ति चेत् शब्दे पुनः एतद् वक्तुं न शक्यते अनुमानं चेत् भ्रमात्मकमपि तत्र कदाचित् भवितुमर्हति एवम् अभिप्रायेण शङ्का अस्तु वस्तुतः सिद्धिर्न स्यादिति पर्यन्तं शङ्का अस्ति इष्टसाधनत्वादिसिद्धिरिति भ्रमस्थले भ्रमजन्य अनुमितिस्थले यागे इष्टसाधनत्वं न सिद्ध्यति भ्रमेण वस्तुनः असिद्धेः तथा च निरुक्तहेतोः पक्ष आवृत्तित्वेन व्यभिचारः इति भावः
भ्रमजन्य अनुमितिः या वर्तते तादृशभ्रमजन्य अनुमितिस्थले यागे इष्टसाधनत्वं न सिद्ध्यति। सत्यमस्ति। यतोहि किमर्थं भ्रमेण वस्तुनः असिद्धेः। भ्रमः अस्ति चेत् वस्तुसिद्धिर्न भवति। वस्तु अभावे एव सामान्यतः भ्रमः भवति। यत्र यद्वस्तु नास्ति तद्वस्तु तत्र भासते चेत् भ्रमः इत्येव। तर्हि तत्र इष्टसाधनत्वभ्रमः इत्यस्य कः अर्थः? इष्टसाधनत्वं वस्तुतः तत्र नास्ति इत्यर्थः भवति। तर्हि इष्टसाधनत्वाभावाधिकरणे हेतुः अस्ति इति कृत्वा तत्र किं स्यात्? व्यभिचारः स्यात्। तथा च निरुक्तहेतोः पक्ष आवृत्तित्वेन इति न, पक्षवृत्तित्वेन इत्यपेक्षते। तत्र आवृत्तित्वम् इत्युच्यते चेत् व्यभिचारो न भवति। साध्याभावाधिकरणे प्रकृते पक्षे हेतुरस्ति इति कृत्वा व्यभिचारः समाधत्ते ज्ञानस्य इति। वेदोत्थज्ञानस्य तथा एतत् न सम्भवति। ज्ञानस्य अस्मन्मते सतः प्रमाणत्वेन इत्यादि आरब्धः। अतः अत्र भ्रमः वक्तुं न शक्यते। अस्मन्मते नाम मीमांसकमते। अतः तादृश इष्टसाधनत्वानुमितिः भ्रमात्मिका भवतु, तेन च हेतोः व्यभिचारित्वम् इत्यादि भवता वक्तुं न शक्यते। तत्र वेदोत्थज्ञानस्य किम् अङ्गीक्रियते? प्रामाण्यमस्ति एव। स्वतः प्रामाण्यं तु अस्ति एव। अनन्तरमत्र दोषादिकं वक्तुं न शक्यते। करणे दोषज्ञानं बाधज्ञानं वा किमपि वेदस्थले वक्तुं न शक्यते इति कृत्वा पुनः अप्रामाण्यशङ्कायाः निवृत्तिद्वारा स्वतः प्रामाण्यं पुनः प्रतिष्ठितं भवति इत्यभिप्रायः। दोषाभावेन इति बाधः द्वेधा भवति। विषयस्य याथार्थ्याभावेन उत्तरकालं जायमानेन अपरेण ज्ञानेनैव पूर्वज्ञानस्य भ्रमत्वनिश्चयः यथा नेदं रजतमिति। द्वेधा बाधः भवति इति दोषाभावेन इत्यत्र दोषाद्यभावे प्रमात्वस्यैव सिद्धे इत्यस्ति। दोषाद्यभावे इत्यत्र तत्र दोषाद्यभावेन इत्यस्ति। अस्तु, अत्र अवतरणिकायाम् अत्र मूले दोषाद्यभावेन दोषाद्यभावे अत्र दोषाभावेन इत्यस्ति। अस्तु, बाधो द्वेधा भवति। विषयस्य याथार्थ्याभावेन उत्तरकालं जायमानेन अपरेण ज्ञानेनैव पूर्वज्ञानस्य भ्रमत्वनिश्चयः। इदानीम् इदं रजतम् इति ज्ञानं जातं पूर्वं। शुक्तौ इदं रजतमिति ज्ञानं प्रथमतः जातं। तत्र याथार्थ्याभावेन तत्र याथार्थ्यं नास्ति। यतोहि रजतत्वाभावाधिकरणे शुक्तौ रजतत्वं भासते इति याथार्थ्यं नास्ति। अतः विषयस्य याथार्थ्यं नास्ति। भ्रमः आसीत् पूर्वं, याथार्थ्यं नास्ति इति कृत्वा उत्तरकालं जायमानं यद् अपरं ज्ञानं किं समीपे गत्वा सः पश्यति नेदं रजतमिति ज्ञायते। अतः उत्तरकालं जायमानं यद् अपरं ज्ञानं नेदं रजतमित्यादि तेन ज्ञानेन पूर्वज्ञानस्य भ्रमत्वनिश्चयः भवति। तर्हि पूर्वं शुक्तौ दूरात् यदा दृष्टं शुक्तौ इदं रजतमिति ज्ञानं जातमासीत्। दूरात् मया यदा दृष्टं शुक्तौ इदं रजतमिति ज्ञानं जातं तज्ज्ञानं भ्रमः इत्येवं निश्चिनोति पुरुषः। अतः इति तत्र बाधः भविष्यति। सम्यगस्ति? इदमेकम्। द्वितीयं यथा वा शङ्खादौ श्वैत्यनिश्चयेऽपि चक्षुर्निष्ठकामलादिदोषेण पूर्वं जातस्य शङ्खनिष्ठपीतिमज्ञानस्य भ्रमत्वनिश्चयः अपरः। करणे दोषज्ञानम् इदञ्च बाधज्ञानं पूर्वोक्तं बाधज्ञानं यथा वा इत्याद्युच्यमानं करणे दोषज्ञानं। यथा वा शङ्खादौ श्वैत्यनिश्चयेऽपि पूर्वमेव ज्ञायते शङ्खे श्वेतवर्णः वर्तते इति पूर्वमेव ज्ञायते, तथापि चक्षुर्निष्ठकामलादिदोषेण चक्षुषी कामलादिदोषः वर्तते। कामल इति रोगविशेषः सर्वं पीतवर्णात्मकं दृश्यते इति। तत्र
चक्षुषि अपि पित्तवशात् तथा अयं रोगः भवति इति पित्ताधिक्यादिवशात्। अतः तत्र पित्तरूपदोषः तत्र चक्षुषि वर्तते इति कृत्वा तादृशचक्षुर्निष्ठकामलादिदोषः अस्ति इति पूर्वं जातस्य शङ्कनिष्ठपीतिमज्ञानस्य भ्रमत्वनिश्चय अत्र पूर्वं जातमिति कामलादिदोषादनन्तरं यद्यपि बहुपूर्वं शैत्यनिश्चयः अस्ति तथापि कामलादिदोषादनन्तरं यः पीतिमनिश्चयः शङ्खः पीतरूपवान् इत्येवं यः निश्चयः यज्ञानं तस्य भ्रमत्वं निश्चीयते यतोहि तत्र कामनादोषः अस्ति इति पुरुषः जानाति अस्मान् मम विपरीतभानं जायमानमस्ति इति गृह्णाति न ह्यत्र उभयविधोऽपि बाधः अस्ति यागे इष्टसाधनत्वस्य अबाधात् वेदस्य विश्वसनीयत्वाच्च अतः निर्दोषात् वेदाज्जायमानम् इष्टसाधनत्वज्ञानं भ्रमात्मकमेव इत्यवश्यं यागे इष्टसाधनत्वं वास्तवमेव अत्र उभयविधोऽपि बाधो नास्ति अत्र इदम् एवं न अनेन यागेन फलं न जायते इत्येवम् अस्य यागस्य फलजनकत्वं नास्त्येव इति वक्तुं न शक्यते यदा कदाचित् यागः कृतः फलं न लब्धं चेदपि तत्र सामग्र्यां कश्चन दोषः भवेत् इदानीं तत्र एवं चिन्तयितुं शक्यते अवघातेनैव वितुषीकरणं कर्तव्यमित्यस्ति इदानीं याज्ञिकास्तु पूर्वमेव सिद्धान् तण्डुलानादाय तत्रापि न पूर्वमेव सिद्धं पिष्टमादाय पुनः अवघातेषु मन्त्रपूर्वक उच्चारकत्वेन एवं त्रिवारं यथा नाटकादिकं भवति तद्वत् कुर्वन्ति तेन च नियमः पूर्वं भवति वा इति ज्ञायते सिद्धे मन्त्राः प्रयोक्तव्याः इति वर्तन्ते इदं तु काम्यस्थले न भवति काम्यस्थले सर्वांशे यथावदनुष्ठानं कर्तव्यं भवति नित्यस्थले सिद्धे मन्त्राः प्रयोक्तव्याः इति वक्तुं शक्यते यतोहि नित्ये यथाशक्तिन्यायः अस्ति काम्ये तु न भवति काम्ये यथाशक्तिन्यायो नास्ति तस्मात् सिद्धे मन्त्राः प्रयोक्तव्याः इत्यनुग्रहः काम्ये न भवति अतः सर्वांशे तत्र तथैव अनुष्ठानं कर्तव्यम् अतः यागानुष्ठानं कृतं चेदपि अस्मभ्यं फलं न लब्धम् इति उच्यते यथा अवघातः कर्तव्यः आसीत् तथा अवघातः कृतो वा न कृतः भवति अतः किञ्च मन्त्रार्थ अनुसन्धानपूर्वकतया तत्र कर्तव्यम् इत्येवम् अनुमन्त्रणादीनां स्वरूपं यदा उच्यते मन्त्रार्थं संस्मरन्नेव शेषिणं तन्मना भूत्वा इत्यादि तत्र लक्षणानि उच्यन्ते मन्त्रार्थज्ञानमपेक्षते इदानीं मन्त्रार्थज्ञानं तथा विशेषतः न भवति अनुष्ठानकर्तॄणाम् इति कृत्वा तल्लोपः अस्ति क्रियायां लोपः भवति नियमेन अवघातादिक्रिया अस्ति चेत् अवश्यं लोपो भवति पेषणकाले पिष्टस्यैव पेषणं भवति इदानीम् अतः तादृशः दोषः अस्ति इति कृत्वा फलं न लभ्यते सामग्र्यां वैलक्षण्यमस्ति इदमस्ति विकलता अस्ति तस्मात् फलं न भवति अतः अत्र जायमानं यद् बाधज्ञानं न भवति इति न वदामः बाधज्ञानं भवेत् बाधज्ञानं नाम तद् अरे अस्य यागस्य अनेन यागेन फलं नैव लब्धम् इत्येवं ज्ञानं भवेत् पुत्रकामेष्टियागः द्वित्रिवारं कृतश्चेदपि पुत्रोत्पत्तिर्न जाता इत्यपि लोके दृश्यते अतः तत्र सामग्र्यां विकलता अस्ति इत्येव वक्तव्यं भवति अन्यागतिर्नास्ति मया सर्वा अपि सामग्री यथावदेव सम्पादिता तथापि न जातम् इति निर्णेतुं न शक्यते इति निर्णेतुं न शक्यते यतोहि तत्तत्पुरुषाणां तत्र तत्र तथैव अर्थानुसन्धानमस्ति वा अथवा ईषदन्यथा भावः तत्र जातो वा इत्यादि तत्र सर्वम् आलोचनीयं भवति अतः यागस्य फलजनकत्वं नास्त्येव इति उन्नेतुं न शक्यते स्थलविशेषे फलं न जातं चेत् तत्र सामग्र्यां विकलता अस्ति इत्येव उन्नयनं भवति अतः अत्र प्रथमं यद् बाधज्ञानं तत् प्रामाणिकं नास्ति तत्र भवेत् अनेन यागेन मम फलं न लब्धं तत्र अनेन चतस्रः पुत्रकामेष्टयः कृताः तथापि पुत्रोत्पत्तिर्न जाता अन्येन तावत् 10 पुत्रकामेष्टिः कृता अस्ति तथापि पुत्रोत्पत्तिर्न जाता अस्तु अन्येन तावत् कारीरीष्टिः कृता अस्ति तथापि वृष्टिर्न जाता इत्यादि तत्र सामग्र्यां वैलक्षण्यं विकलता अस्ति इत्येव वक्तव्यं तद्वशात्
फलजनकत्वं नास्त्येव इति उन्नयनं कर्तुं न शक्यते। अतः प्रथमं यदस्ति तदत्र नास्ति। प्रथमः दोषो नास्ति। द्वितीयं करणे दोषज्ञानं तदपि नास्ति। किमर्थं? नाम यथा मया वेदः पठ्यते तथा अन्येनापि पठ्यते। अतः तत्र शब्दस्य वस्तुतः मया अन्यथा श्रुतमित्यादि न भवति। मम श्रवणेन्द्रिये दोषः इत्यादिकं किमपि न भवति। तत्र एवमेव वाक्यमस्ति। सर्वे तथैव पठन्ति। पुरुषदोषात् शब्दे दोषः इत्यपि वक्तुं न शक्यते। पुरुषः एव नाङ्गीक्रियते। अतः करणे दोषज्ञानमपि नास्ति, बाधज्ञानमपि वस्तुतः नास्ति इति। अतः न ह्यत्र उभयविध अपि बाधः अस्ति, एकोऽपि नास्ति इत्यर्थः। यागे इष्टसाधनत्वस्य अबाधात् बाधा वक्तुं न शक्यते। अतः प्रथमं नास्ति। वेदस्य विश्वसनीयत्वाच्च करणे दोषज्ञानमिति वक्तुं न शक्यते। वेदः विश्वसनीयः न विश्वसनीयः इति किमर्थं लिखितं? पुरुषगत यथा पूर्वमुक्तं पुरुषगतभ्रमप्रमा प्रमादादिदोषाः शब्दे सम्भाव्यन्ते इति यदा उक्तं तदनुरोधेन अत्र विश्वसनीयत्वाच्च इत्येवम् उक्तम्। अतः निर्दोषाद् वेदाज्जायमानम् इष्टसाधनत्वज्ञानं प्रमात्मकमेव, दोषः एकोऽपि नास्ति इति कृत्वा वेदाज्जायमानं यद् ज्ञानं तद् प्रमात्मकं क्षन्तव्यः। इष्टसाधनत्व अनुमितिः वेदमूलिकाया अनुमितिः स प्रमात्मिक इत्येव अवश्यं स्वीकार्यं। प्रमायाः वस्तुसाधकत्वमस्ति इति कृत्वा इष्टसाधनत्वं यद्विद्यते यागे तद्वस्तुतन्त्रेऽप्यस्त्येव इति निश्चेतुं शक्यते। तथा च भ्रमजन्य अनुमितेरेव अस्मन्मते अभावेन न दोषः इति भावः। भ्रमजन्य अनुमितिरत्र नास्त्येव। द्वितीयं सल्लिङ्गकपरामर्शस्य इति पुनः द्वितीयं दूषणमुक्तं। तत्र उच्यते ज्ञानस्य परतः प्रामाण्यमिति वादिनां मतेऽप्यः सल्लिङ्गकेति। स्वतः प्रामाण्यम् अङ्गीकृत्य पूर्वमुक्तं तद् ये हि नाङ्गीक्रियते तेषां कृते अस्माभिरुत्तरम् उक्तं न भवति। अतः एतदुक्तं सल्लिङ्गकपरामर्शस्य इत्येवम्। इदं परैरपि तथा स्वीक्रियते इति। प्रकरणार्थमुपसंहरति अतः सिद्धं शक्यतावच्छेदकस्य अतिप्रसक्तत्वेपि इत्येवं। शक्यतावच्छेदकस्य व्यापारत्वं शक्यतावच्छेदकमिति पक्षश्चलति। अतिप्रसक्तत्वेपि भोजन आनयनादावपि तस्य तत्त्वेपि पूर्वोक्तरीत्या व्यापारः इति यदि उच्यते तर्हि धात्वर्थोऽपि कश्चन व्यापारः एव। तथैव उक्तं भोजनानयनादि भक्षयति आनयति इत्यादि धातुना बुद्ध्यमानं भोजनम् आनयनम् एते सर्वेपि व्यापाराः एव। अतः तत्रापि व्यापारत्वमस्ति। अतः तत्त्वेपि अतिप्रसक्तत्वेपि विशेषलाभः व्यापारस्य लोके इच्छारूपत्वं वेदे अलौकिकधर्मत्वं तस्य अयमत्र प्रवर्ततामित्याकारकत्वम् इत्येतद्रूपविशेषलाभः। व्यापारस्य विशेषः नाम कः? अयं व्यापारविशेषः इति कः विशेषः इति चेत् तदुक्तं लोके इच्छारूपत्वेन अवगमः, वेदे अलौकिकधर्मत्वेन अवगमः, अयमेकः विशेषः। व्यापारविशेषः इच्छारूपव्यापारविशेषः। अयं व्यापारः इच्छारूपः इति लोके ज्ञातव्यं भवति। वैदिकस्थले अयं व्यापारः अलौकिकधर्मरूपः इति ज्ञातव्यं भवति इति एकः। द्वितीयं तस्य अयमत्र प्रवर्ततामित्याकारकत्वमपि ज्ञातव्यम्। उभयत्र लोके वा वेदे वा अयमत्र प्रवर्ततामित्याकारकत्वं। लोके इच्छारूपत्वम् अवधारितं चेन्नालम् इच्छा मम सुखं भवतु इत्यपि इच्छा भवति। अतः तादृश इच्छा याः इतोपि विशेषलाभः अपेक्षते। व्यापारस्य विशेषः इच्छायाः विशेषः प्रवर्तन तच्च आकारवशात् लभ्यते। अतः अयमत्र प्रवर्ततामित्याकारकत्वरूपविशेषः अपि अस्माभिरवधारणीयः भवति इत्येवम्। एतादृशविशेषलाभः अत्र सम्भाव्यते। अनन्तरं संसर्गलाभः। अत्र संसर्गः स्वविषयकज्ञानविशेषजन्य अनुमितिप्रयोज्यत्वरूपसंसर्गलाभः। अयमपि शब्दः अयमपि संसर्गोऽपि विशेषतः ज्ञातव्यः। अनन्तरं तत्र एतदपि अस्माभिः ज्ञातव्यम् इति व्यापारविशेषोऽपि ज्ञातव्यः इत्येवम्। इति शब्दः लोकवेदसाधारण्येन व्यापारत्वमेव लिङ्गादिशक्यतावच्छेदकम् इत्यर्थसमाप्तिसूचकः। निरुक्तसंसर्गलाभश्चेति यः आरब्धः विषयः
तदत्र एकं निरुक्त लोकवेदसाधारण्येन व्यापारत्वमेव लिङ्गादेशपदशक्यतावच्छेदकमिति यः विषयः इदानीं प्रस्तूयमानः अस्ति, अयं विषयः अत्र समाप्स्यते इत्येवम् अभिप्रायेण तथा इति शब्दः तत्र प्रयुक्तः अस्ति इति। तत्र इतोऽपि अंशः एकः द्रष्टव्यः। पूर्वं तत्र निरुक्त तादृशसंसर्गप्रतीतितः विशेषप्रतीतिः इत्येवं क्वचित् निरूपितमासीत्। अतः तस्य अपेक्षा नास्ति इति अत्र स्पष्टम्। यतोहि विशेषलाभः निरुक्तसंसर्गलाभश्च इत्यनेन तत्र उभयमपि विशेषतः अवधारितम् इत्येवम् उभयोः अपि प्राधान्यमस्ति। संसर्गविशेषलाभात् अन्यस्य लाभः इत्यादि अत्र अभिप्रेतं नास्ति इति एवं गम्यते। तदुत्तरकाले अपरः द्वितीयः पक्षः तत्र निरूप्यमाणः अस्ति। सः श्वः अग्रिमकक्षायां भवतु। नमस्कारः।